ఓం శ్రీ సాయిరామ్. భగవాన్ శ్రీ సతీసాయి బాబా వారి దివ్య చరణార విందాలకు అనంతకోటి ప్రణామాలు సమర్పించుకుంటూ ప్రేక్షక శ్రోతలందరినీ ఈనాటి వేదం శిక్షణ తరగతికి సాదరంగా ఆహ్వానిస్తున్నాం. ఈనాడు మనం నేర్చుకోబోయే మంత్రం తైత్రీయ ఉపనిషత్తులోని బ్రహ్మానందవల్లి. బ్రహ్మానందవల్లి మొదటి భాగంలోకి అడుగుపెట్టే ముందు గణపతి ప్రార్థనను మనం కలిపి చెప్పుకుందాం. गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्. ఈ బ్రహ్మానందవల్లి కూడా ఒక శాంతి మంత్రంతో ప్రారంభమవుతుంది. అది సహనావవతు సహనౌ భునక్తు. ఆ మంత్రాన్ని మొదట మనం నేర్చుకుందాం. నేను ఒకసారి చెప్తాను, తిరిగి 2 సార్లు చెప్పండి. ఓం సహనావవతు. ఓం సహనావవతు. ఓం సహనావవతు. సహనౌ భునక్తు. సహనౌ భునక్తు. సహనౌ భునక్తు. సహ వీర్యం కరవావహై. సహ వీర్యం కరవావహై. సహ వీర్యం కరవావహై. తేజస్వినావధీతమస్తు. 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 మా విద్విషావహై. మా విద్విషావహై. మా విద్విషావహై. తేజస్వినావధీతమస్తు. మా విద్విషావహై. తేజస్వినావధీతమస్తు. మా విద్విషావహై. తేజస్వినావధీతమస్తు. మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. ఓం శాంతి శాంతి శాంతి. ఇప్పుడు మనం ఈ శాంతి మంత్రాన్ని పూర్తిగా ఒకసారి చెప్పుకుందాం. ఓం సహనావవతు సహనౌ భునక్తు. సహ వీర్యం కరవావహై. తేజస్వినావధీతమస్తు. మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. బ్రహ్మవిదాప్నోతి పరం. బ్రహ్మవిదాప్నోతి పరం. బ్రహ్మవిదాప్నోతి పరం. తదేషాభ్యుక్తా. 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 సత్యం జ్ఞానమనంతం బ్రహ్మ. సత్యం జ్ఞానమనంతం బ్రహ్మ. సత్యం జ్ఞానమనంతం బ్రహ్మ. యో వేద నిహితం గుహాయాం. యో వేద నిహితం గుహాయాం. యో వేద నిహితం గుహాయాం. పరమే వ్యోమన్. పరమే వ్యోమన్. పరమే వ్యోమన్. యో వేద నిహితం గుహాయాం పరమే వ్యోమన్. యో వేద నిహితం గుహాయాం పరమే వ్యోమన్. यो वेदनिहितं गुहायां परमे व्योमन् सोऽश्नुते सोऽश्नुते
सोऽश्नुते सर्वान् कामान् सः सर्वान् कामान् सः सर्वान् कामान् सः सोऽश्नुते सर्वान् कामान् सः सोऽश्नुते सर्वान् कामान् सः सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति ब्रह्मणा विपश्चितेति ब्रह्मणा विपश्चितेति तस्माद्वा तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः एतस्मादात्मन आकाशः सम्भूतः एतस्मादात्मन आकाशः सम्भूतः तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः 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 वायोरग्निः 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 अग्नेरापः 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 अद्भ्यः पृथिवी अद्भ्यः पृथिवी अद्भ्यः पृथिवी पृथिव्या ओषधयः पृथिव्या ओषधयः पृथिव्या ओषधयः ओषधीभ्योऽन्नम् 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 अन्नात् पुरुषः अन्नात् पुरुषः अन्नात् पुरुषः स वा एष पुरुषो नरसमयः स वा एष पुरुषो नरसमयः स वा एष पुरुषो नरसमयः तस्येदमेव शिरः तस्येदमेव शिरः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयं दक्षिणः पक्षः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमुत्तरः पक्षः अयमुत्तरः पक्षः अयमात्मा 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 इदं पुच्छं प्रतिष्ठा इदं पुच्छं प्रतिष्ठा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति మనం ఈ పారాగ్రాఫ్ మొత్తం ఒకసారి కలిపి చెప్పుకుందాం. బ్రహ్మవిదాప్నోతి పరం దగ్గర నుంచి. ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्मा यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः
स वा एष पुरुषो नरसमयः तस्येदमेव शिरः अयम् दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदम् पुच्छम् प्रतिष्ठा तदप्येष श्लोको भवति। अन्नाद्वै प्रजाः प्रजायन्ते अन्नाद्वै प्रजाः प्रजायन्ते अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगुश्रिताः याः काश्च पृथिवीगुश्रिताः याः काश्च पृथिवीगुश्रिताः अथो अन्नेनैव जीवन्ति अथो अन्नेनैव जीवन्ति अथो अन्नेनैव जीवन्ति अथैनदपि यन्त्यन्ततः अथैनदपि यन्त्यन्ततः अथैनदपि यन्त्यन्ततः अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति सर्वं वै तेन्नमाप्नुवन्ति सर्वं वै तेन्नमाप्नुवन्ति येनं ब्रह्मोपासते येनं ब्रह्मोपासते येनं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते अन्नात् भूतानि जायन्ते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते जातान्यन्नेन वर्धन्ते जातान्यन्नेन वर्धन्ते अद्यतेति च भूतानि अद्यतेति च भूतानि अद्यतेति च भूतानि तस्मादन्नं तदुच्यत इति तस्मादन्नं तदुच्यत इति तस्मादन्नं तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् तस्माद्वा एतस्मादन्नरसमयात् तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तर आत्मा प्राणमयः अन्योन्तर आत्मा प्राणमयः अन्योन्तर आत्मा प्राणमयः तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः स वा एष पुरुषविध एव स वा एष पुरुषविध एव स वा एष पुरुषविध एव तस्य पुरुषविधताम् तस्य पुरुषविधताम् तस्य पुरुषविधताम् अन्वयं पुरुषविधः अन्वयं पुरुषविधः अन्वयं पुरुषविधः तस्य प्राण एव शिरः तस्य प्राण एव शिरः
तस्य प्राण एव शिरः व्यानो दक्षिणः पक्षः व्यानो दक्षिणः पक्षः व्यानो दक्षिणः पक्षः अपान उत्तरः पक्षः अपान उत्तरः पक्षः अपान उत्तरः पक्षः आकाश आत्मा आकाश आत्मा आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा पृथिवी पुच्छं प्रतिष्ठा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति మనం అన్నాద్వై ప్రజా ప్రజాయంతే అక్కడి నుంచి ఇక్కడి వరకు ఒకసారి కలిపి చెప్పుకుందాం. అన్నాద్వై ప్రజా ప్రజాయంతే యాః కాశ్చ పృథివీగశ్రితాః అథో అన్నేనైవ జీవంతి అథైనదపి యంత్యంతతః అన్నగుం హి భూతానాం జ్యేష్ఠం తస్మాత్ సర్వౌషధముచ్యతే సర్వం వై తేన్నమాప్నువంతి येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यतेति च भूतानि तस्मादन्नं तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तर आत्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः तस्य प्राण एव शिरः व्यानो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति. తైత్రేయ ఉపనిషత్తులోని బ్రహ్మానందవల్లిలో మొదటి భాగం ఇప్పటితో మనం పూర్తి చేసుకుంటున్నాం. పూర్తి చేసుకునే ముందు ఈరోజు నేర్చుకున్నటువంటి మంత్రాలన్నీ ఒకసారి కలిపి చెప్పుకుందాం. వచ్చే భాగంలో బ్రహ్మానందవల్లి రెండవ భాగం మనం నేర్చుకుందాం. सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै. ॐ शान्ति शान्ति शान्तिः. ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्मा यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्नेरापः अद्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषोऽन्नरसमयः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा
तदप्येष श्लोको भवति अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगश्रिताः अथो अन्नेनैव जीवन्ति अथैनदपि यन्त्यन्ततः अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यतेति च भूतानि तस्मादन्नं तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तर आत्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः तस्य प्राण एव शिरः व्यानो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर हरिः ॐ तत्सत् श्री साईश्वरार्पणमस्तु ॐ शान्ति शान्ति शान्तिः।